श्रीशिवार्तिहारस्तोत्रं महागणाधिपतये नमः श्रीमात्रे नमः ॐ नमः शिवाय ॐ श्री सायिनाथाय नमः श्रीशम्भोमयि करुणाशिशिरां दृष्टिं दिशन् सुधावृष्टिं सन्तापा మాబా కురుమే మంతా పరమేష తవ దయాయా హస్యం అవసిదామి యదార్తి భిర భిర నుగునా మిద మోకసోహం సాంగలుమే తవ సన్నవసిదామి యందకశాసన న దే రంతివ ఏషా స్మరతో పి నార్తిరి కీర్తి కళయసి శివ పాహీతి క్రందన్ సీదా किमुचितमिदम् आदिश्याघवृतो ममन्तर्यामिन्न सावघात्मेति आर्ते शमध्यय से मा किं रोयां तव कृपैगपात्रा तव मयि करुणां घटयितुं विभो नालं आक्रष्टुं दाम्बु बलादलमिह मद्दैन्यमिति समाश्वसिमि त्वं सर्वज्ञोऽहं पुनरज्ञो नीशोऽहमीश्वरस्वमसि त्वं मयि दोषान् गुणयसि किं कथये तुदधि किं दया मामुपेक्षते

सतां गिरां त्वां शरणं गतोऽस्मि बालय कलमसि तेष्विष पक्षपातान् माम् इति श्री श्रीधर वेङ्कटेश्यकृतम् आर्तिहारस्तोत्रम्